नमस्कारः मित्राणि, अद्य वयं केचन संख्याविशेषान् ज्ञास्यामः। 6 ऋतवः वसन्तः, ग्रीष्मः, वर्षः, शरत्, हेमन्तः, शिशिरः। 7 ऋषयः कश्यपः, अत्रिः, भरद्वाजः, विश्वामित्रः, गौतमः, जमदग्निः, वसिष्ठः। 8 दिक्पालकाः इन्द्रः, अग्निः, यमः, निरुतिः, वरुणः, वायुः, कुबेरः, ईशानः। 9 ग्रहाः आदित्यः, सोमः, भौमः, सौम्यः, बृहस्पतिः, भार्गवः, मन्दः, राहुः, केतुः। 10 मत्स्यः, कूर्मः, वराहः, नरसिंहः, वामनः, परशुरामः, श्रीरामः, श्रीकृष्णः, बुद्धः, कल्किः। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।